శ్రీ గురుభ్యో నమః. శ్రీ సుబ్రహ్మణ్యాష్టోత్తర శతనామ స్తోత్రము. శక్తిహస్తం విరూపాక్షం శిఖివాహ షడాననం దారుణం రిపురోగఘ్నం భావయే కుక్కుటధ్వజం. ఓం స్కందో గుహః షణ్ముఖశ్చ పాలనేత్రసుతః ప్రభుః పింగళః కృత్తికాసూను శిఖివాహో ద్విషడ్భుజः. ద్విషణ్నేత్రశక్తిధరः పిసితాశप्रभञ्जनः तारकासुरसंहारी रक्षो बलविमर्दनः. मत्तः प्रमत्तोन्मत्तश्च सुरसैन्यसुरक्षकः देवसेनापतिः प्राज्ञः कृपालु भक्तवत्सलः. उमासुतशक्तिधरः कुमारः क्रौञ्चधारणः सेनानीरग्निजन्मा च विशाखः शङ्करात्मजः. शिवस्वामी गणस्वामी सर्वस्वामी सनातनः अनन्तशक्तिरक्षोभ्यः पार्वतीप्रियनन्दनः. गङ्गासुतशरोद्भूताहुतः पावकात्मजः जृम्भः प्रजृम्भः उजृम्भः कमलासनसंस्तुतः. एकवर्णो द्विवर्णश्च त्रिवर्णः सुमनोहरः चतुर्वर्णः पञ्चवर्णः प्रजापतिरहर्पतिः. अग्निगर्भस्य मीगर्भो विश्वरेतासुरारिः हरिद्वर्णः शुभकरः वटुश्च वटुवेशभृत्. पूषागभस्तिर्गहनः चन्द्रवर्णः कलाधरः मायाधरो महामायी कैवल्यशङ्करात्मजः. विश्वयोनिरमेयात्मा तेजोनिधिरनामयः परमेष्टि परब्रह्मा वेदगर्भो विराट्सुतः. पुलिन्दकन्या भर्ता च महासारस्वतावृतः आश्रिताखिलदाता च चोरघ्नो रोगनाशनः. अनन्तमूर्तिरानन्दः शिखण्डकृतकेतनः दम्भः परमदम्भश्च महादम्भो वृषाकपिः. कारणोत्पत्तिदेहश्च कारणातीतविग्रहः अनीशवरोऽमृतः प्राणः प्राणायामपरायणः. विरुद्धहन्ता वीरघ्नः रक्तस्यामगलोधरः सुब्रह्मण्यो गुहप्रीतो ब्रह्मण्यो ब्रह्मणप्रियः. इति श्री सुब्रह्मण्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णं शुभम्.